ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। हरिः ॐ। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेस्वारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवार्थिसम्पुनां सिद्धि वन्दे सारजनार्दन। याज्ञवैक्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोध सदा ध्यानपरायणौ आनन्दं निलयं वन्दे योगानन्दमुनीश्वरम्। वेदान्तवेद्यं सकलादवैद्यं दया सुधा सिन्धुरदन्तरूपम् श्रेयाज्ञवैक्यं परिपूर्णचन्द्रं सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि पञ्चदशो पञ्चदशोऽध्यायः। श्रीपुरुषोत्तमयोगः। श्रीभगवानुवाच ओघतेन ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। अस्मत्थमेनं सुविरोढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमागितव्यं यस्मिन् गतानानि वर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये ततः प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः नन्दे पारनिवर्तन्ते तद्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः। मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्छुवा प्रजुवात्मति स्मरः गृहीत्वैतानि सञ्जाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तश्च।